शङ्कराय च मयस्तराय च नमः शिवाय च शिवतराय च नमस्तेत्याय च कूर्याय च नमः पाद्याय च भाग्याय च नमः प्रसरणाय चोत्तरणाय च नमः आधार्याय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमः रुद्राय च भीमाय च नमो अग्रे शेष नमो वृक्षेभ्यो।